शुक्लांबर विष्णु शशिवर्म चुभुज प्रसन्न व्यात्सोपशात दीप्व ब्रह्मों से ज्योतिषा प्रभुर व्यय सौभाग्य देहुत्रंश सर्वान् काम से देह मे महाकाली महालक्ष्मी महादेवी महासरस्वतीस्वरूपाश्रीवाराहीदेव्यै नमः ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मी प्रचोदयात् श्री महालक्ष्मी देवये नमः शिव शक्तिया युक्तो यदि भवति शक्त प्रभवितुम न चे देवं देवो नखलु कुशल हस्पंदितुमपि अतस्वामाराधये हरिहर विदिंद्याधिविरपि

जातवेदसे सुनवामसो मम रातीयतो निदधातिवेदः स नःपर्षदतिदुर्गानि विश्वानावेव सिन्धुं दुरिदात्यग्निः तामग्निवर्णां तपसाज्ज्वलन्तीं वैरोचनीं कर्मफलेषु जुष्टाम् दुर्गा देवी गुम शरणमहम प्रपद्ये सुतरसी तरसेसे नम अं पारयो अस्म वस्तिर दुर्गा विश्वा पोष्य पृथ्वी भवा लोकाय तनयायो विश्वानिनो दुर्गहा जात न न वा दुरितातिपर्शि अग्ने अत्रिवन्मनसा गृणा नो अस्माकं बोध्यविता तनूनां पृतनाजितगुं सहमानमुग्रमग्निगुं हुवेमपरमात्सधस्तात् स नः पर्षदति दुर्गानि विश्वाक्षामद्देवोऽतिदुरितात्यग्निः प्रत्नोषिकमेढ्यो अध्वरेषु सनाश होता नव्यस्य सस्य स्वां च तनुवं पिप्रियस्वा अस्मभ्यं च सौभगमायजस्व गोभिर्जुष्टमयुजोनिषिक्तं तवेन्द्रविष्णोरनुसंचरेम नाकस्य पृष्ठमभिशम्बसानो वैष्णवीं लोकमिहमादयन्ताम् का ॐ कात्यायनाय विद्महे कन्यकुमारि धीमहि तन्नो दुर्गिः प्रचोदयात् ॐ दुं दुर्गायै नमः ॐ देवी सरस्वती वाजेभिर्वाजिनीवती धीनामवित्र्यवतु ॐ श्रीसरस्वत्यै नमः ॐ श्रीमहाकाली महालक्ष्मी महादेवी महासरस्वतीस्वरूपश्रीवाराहीदेव्यै नमः ॐ क्लीं कृष्णाय गोविन्दाय गोपीजनवल्लभाय नमः